श्रीकुलदेवी स्तोत्रम्। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता। लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम्। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानी वन्दे त्वां राजगौरवम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी। कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम्। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी। त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम्। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवम्। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी। वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी। कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी। प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनम्। कुलाष्टकमिदं पुण्यं। नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां। पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतम्। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतम्। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवम्। त्वदीये कुले जातः त्वामेव शरणं गतः त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः। सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा तथा लोकेषु सप्तसु। स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु। स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। ॐ नमस्ते श्रीकुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता लौकिकज्ञानप्रकाशिनी। वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी। आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत्। विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं। त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी। भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते। महादेवप्रियं करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहि मां शरणागतं। चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं। त्वदीये कुले जातः त्वामेव शरणं गतः। त्वद्वत्सलोऽहम् आद्ये त्वं रक्ष रक्षाधुना। पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे। सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं। कुलाष्टकमिदं पुण्यं नित्यं यः सुकृती पठेत्। तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी। कुलदेवी स्तोत्रमिदं सुपुण्यं ललितं तथा। अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायवग्न्योर्नभसस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनितॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निसोममयं विश्वं यत एतदशेषतः। ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः। जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः। नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधाभुजः। इति श्रीपितृस्तोत्रं सम्पूर्णम्।